इन्द्रादयो ऊचुः जटाकटाहयुक्तमुण्डप्रान्तविस्तृतं हरे अपाङ्गक्रुद्धदर्शनोपहारचूर्णकुन्तलः प्रचण्डवेगकारणेन पिञ्जलः प्रतिग्रह सक्रुद्धताण्डवस्वरूपधृग्विराजते हरिः अथेह व्यूहपार्ष्णिप्राग्वरूथिनी निषङ्गिणः तथाञ्जनेयऋक्षभूपसौरबालिनन्दनाः प्रचण्डदानवानलं समुद्रतुल्यनाशकाः नमोऽस्तु ते सुरारिचक्रभक्षकाय मृत्यवे कलेवरेस्कषायवासहस्तकार्मुकं हरे उपासनोपसङ्गमार्थदृग्विशाखमण्डलम् हृदि स्मरन् दशाकृते कुचक्रचौर्यपातकं वितार्यते प्रचण्डताण्डवाकृतिः स राघवः प्रकाण्डकाण्डकाण्डकर्मदेहछिद्रकारणं कुकुट्कुट्कुट्कोणपात्मजाभिमर्दनम् तथाङ्गुणं गुणं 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 गुणेन दर्शयन् कृपीटकेशलङ्घमीशमेकराघवं भजे सवानरान्विता तथा प्लुतं शरीरमसृजा विरोधि मेधसाङ्ग्रमांसगुल्मकालखण्डनैः महासिपाशशक्तिदण्डधारकैः निशाचरैः परिप्लुतं कृतं शवैश्च येन भूमिमण्डलम् विशालदंष्ट्रकुम्भकर्णमेघरावकारकैः तथा हि रावणाद्यकम्पनातिकायजित्वरैः सुरक्षितां मनोरमां सुवर्णलङ्कनागरीं निजास्त्रसङ्कुलैरवेद्यकोटमर्दनं कृतः प्रबुद्धबुद्धयोगिभिः महर्षिसिद्धचारणैः विदेहजाप्रिया सदा नुतोस्तुतो च स्वस्तिभिः पुलस्त्यनन्दनात्मजस्य मुण्डरुण्डछेदनं सुरारियूथभेदनं विलोकयामि साम्प्रतम् करालकालरूपिणं महोग्रचापधारिणं कुमोहग्रस्तमर्कटाच्छभल्लत्राणकारणं विभीषणादिभिः सदा भीषेणनेभिचिन्तकं भजामि जित्वरं तथोर्मिलापतेः प्रियाग्रजम् इतस्ततः मुहुर्मुहुः परिभ्रमन्ति कौन्तिका अनुप्लवप्रवाहप्रासिकाश्च वैजयन्तिका मृदे प्रभाकरश्च वंशकीर्तिनोपदान्नताम् अभिक्रमेण राघवस्य ताण्डवाकृतेः गताः निराकृतिं निरामयं तथा दिसृष्टिकारणं महोज्ज्वलम् अजं विभुं पुराणपुरुषं हरिं निरङ्कुशं निजात्मभक्तजन्ममृत्युनाशकम् अधर्ममार्गघातकं कपीशव्यूहनायकम् करालपालिचक्रशूलतीक्ष्णभिन्दिपालकैः कुठारसर्वलासिधेनुकेलिशल्यमुद्गरैः सुपुष्करेण पुष्कराञ्च पुष्करास्त्रमारणैः सदा प्लुतं निशाचरैः सुपुष्करं च पुष्करम् प्रपन्नभक्तरक्षकं वसुन्धरात्मजाप्रियं कपीशवृन्दसेवितं समस्तदूषणापहम् सुरासुराभिवन्दितं निशाचरान्तकं विभुं जगत्प्रशस्तिकारणं भजेह राममीश्वरम् जगत्प्रशस्तिकारणं भजेह राममीश्वरम् श्रीरामताण्डवस्तोत्रं सम्पूर्णम्।